वैदिकवाङ्मयस्येतिहासक्रमे पञ्चमोऽयं भागः। अत्र केवलं भाष्यकर्तॄणाम् आचार्याणां नामोल्लेखमात्रमेव वर्तते, अर्थात् तेषां नामस्मरणमेव अत्र विधीयते। तदनन्तरं यथावकाशं यथावसरं यथा आवश्यकता आवश्यकतानुगुणं तेषां विषये चर्चां करिष्यामः। कुण्डिनः भवस्वामी गुहदेवः शुरः भट्टभास्करः स्कन्दस्वामी नारायणः उद्गीथः माधवभट्टः वेङ्कटमाधवः धानुष्कयज्वा आनन्दतीर्थः आत्मानन्दः सायनः माधवः भरतस्वामी गुणविष्णुः उव्वटः महीधरः गोविन्दस्वामी इत्यादयः आचार्याः वेदस्य भाष्यकाराः वर्तन्ते। एवं च ये अत्र न स्मृताः तेषामपि स्मरणं स्थानानुगुणं करिष्यामः, पुनर्मिलिष्यामः अग्रिमभागे।